श्री आदिनाथाय नमः। भक्तांबर स्तोत्र पूज्य मानतुंग आचार्य रचित चमत्कारी स्तोत्र भक्तांबर स्तोत्र। भक्तामर प्रणत मौलिमणि प्रभाना मुद्योतकं दलित पापतमो वितानं सम्यक् प्रणम्य जिनपाद युगं युगादा वालम्बनं भवजले पततां जनानं। यः संस्तुत सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथे स्रोते जगत्रितयचित्तहरैरुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यङ्कैच्छति जन सहसा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तं कस्तेशमसुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोदत नक्रचक्रं को वा तरीतुमलमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्ति वशान्मुनीश कर्तुं सवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभेति किं निजशिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासदाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मा यत्कोकिल किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्तति सन्निबद्धं पापं शनाक्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात् चेतो हरीशति सतां नलनीदलेषु मुक्ताफलधृतिमृपैदिननूदबिन्दु आस्तां तव स्तवनमस्त समस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरण कुरुते प्रभैव। पद्माकरार्चित। तदद्भुतं भुवनभूषणभूतनाथ। भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा। भूत्याश्रितं यहिहनात्म समं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षु। पीत्वा पयशशिखर धृतिदुग्धसिन्धो शारं जलं जलनिधे रसितुं कैच्छेत्। ये हि शान्तरागरुचिभिः परमानुभिस्त्वं निर्मापितस्त्रिभुवनेकललामभूत। तावन्त एव खलु ते प्रणव पृथिव्यां यत्ते समानमपरं नहि रूपमस्ति। वक्त्रं क्वतेव सुरनोरगनेत्रहारी निशेषनिर्जितजगत्रितयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य। यद्वासरे भवति पाण्डु पलाशकल्पं सम्पूर्णमण्डलशशाङ्क कलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रिता श्रीजगदीश्वरनाथ मेकं कस्तान् निवारयति सञ्चरतो यथेष्टं। चित्रं किमत्र यदि त्रिगशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुता चलिता चलेन किं मन्द्ररादिशिखरं चलितं कदाचित्। निधूमवतिरपवर्जित तैल्यपूर कृत्स्नं जगत्रियमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपो परस्वमसि नाथ जगत्प्रकाश। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्बोधरोधरनिरुद्ध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोह महान्धकारं गम्यं न राहुवदनस्य न वारिदानां। विभ्राजते तव मुखाब्ज मनल्पकान्ति विद्योदय जगत्पूर्व शशाङ्कबिम्ब। किं शर्वरीषु शशिनायिन् विवस्वता वा। युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारणं रे ज्ञानं यथा त्वविभाति कृतावकाशं नैवं तथा हरिहरा दिशु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच शकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु एषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भूयेन नान्य कक्षिं मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचीव दिग्जनयति स्फुरदंशुजालम् त्वामामनन्ति मुनयं परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वामावयं विभुमचिन्तमसङ्ख्यमाद्यं ब्रह्माण्मीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त बुद्धस्त्वमेव विबुधा चित्तबुद्धिबोधात् तव शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्ग विधेर्विधानात् व्यक्त्वं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्ति हराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमः श्रीजगत परमेश्वराय तुभ्यं नमो जिनभवो दधिशोषणाय को विस्मयो त्र्यदिनाम गुणैर्शेष तव संश्रितो निरवकाश तया मुनीश दोषैरुपात विविधा शयजातगर्वे स्वप्रान्तरेऽपि न कदाचित् प्रीक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तं स्पष्टोलसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पयो। धरपार्श्ववर्ती सिंहासने मणिमयूख शिखाविचित्रे विभ्राजते तव वपु कनकावदातम् बिम्बं वियद्विलसदंशु लतावितानं तुङ्गोदयादरशिरसीव सहस्ररश्मे कुन्दावतात चलचामरचारुशोभं विभ्राजते तव वपु कलधौतकान्तम् उद्धच्च शाकशुचिनीजर वारिधार मुच्चैस्तटं सुरगिरे रिवशातकौम्भम् छत्रत्रयं त्वविभाति शशाङ्ककान्त मुच्चैस्थितं सगितभानुकर प्रतापं मुक्ताफलप्रकरजाल विवृद्धशोभं प्रख्याप्रयत जगत परमेश्वरत्वं गम्भीरताररवपूरित दिग्विभाग त्रैलोक्यलोकशुभसङ्गम भूतिदक्ष सधर्मराज जय घोषण घोषकसन् खेदुन्दुभिध्वनति ते यशस प्रवादी मन्दार सुन्दरनमेरु सुपारिजात सन्तानकादिकुसुमोत्तरवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्द मरुत्प्रपाता दिव्यादिव पतितते वचसां ततीर्वा शुम्भत्प्रभावलय भूरि विभाविभोत्से लोकत्रये धृतिमतां धृतिमाक्षिपन्ति प्रोददिवाकरनिरन्तर भूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सौम्य सौम्यां स्वर्गापवर्गगममार्ग विमार्गनिष्ठ सद्धर्मतत्त्वकथनैक पटुश्रीलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्वे भाषा स्वभाव परिणाम गुणे प्रयोज उन्निन्द्र हेमनव पङ्कज पुञ्जकान्ति पर्युलसन्नखमयूख शिखाभिरामो पादौ पदानि तव यत्र जिनेन्द्र दत्त पद्मानि तत्र विबुधा परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुजिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृत प्रहतान्धकारा तादृक्कृतो ग्रहगणस्य विकासिनोऽपि चोतन्मदाविलविलोल कपोलमूल मतभ्रमद्भ्रमरनाद विवृद्धकोपम् ऐरावताभमिव मुद्धत मापतन्तं दृष्ट्वा भयं भवति नो। भवदाश्रितानां भिन्नेभकुम्भगलदुज्ज्वल शोणिताक्त मुक्ताफलप्रकरभूषित भूमिभाग बद्धक्रमक्रमगतं हरिनाधिपोऽपि नाक्रामति क्रमयुगा चलसंश्रितं ते कल्पान्तकालपवनो दत्तवानिकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं समयत्यशेषम्। रक्तेषणं समदकोकिल कण्ठनीलं क्रोधोदतं फणिनमुत्फनमापतन्तं आक्रामति क्रमयुगेन निरस्तशङ्कस्त्वन्नामनागदमनि हृदयस पुंस वल्गतुरङ्गगजगर्जित भीमनाद माजोबलं बलवतामपि भूपतीनाम् उद्ददिवाकरमयूख शिखापविध्वं त्वत्कीर्तिनातमयिवाशुभिदा मुपैति कुन्ताग्रभिन्नगजशोणित वारिवाह वेगावतारतरणातुर योध भीमे युद्धे जयं विजितदुर्जय जेयपक्षास्त्वत्पादपङ्कजवना श्रयिनो लभन्ते अम्भोनिधो शुभितभीषण नक्रचक्र पाठिन्नपीठभयडोल्वणवाडवाग्नो रङ्गतरङ्गशिखर स्थितयानपात्रास्त्रासं विहाय भवत स्मरणाद्व्रजन्ति उद्भूतभीषणजलोदर भारभुग्ना श्रोतां दशामुपगत च्युतजीविताशा त्वत्पादपङ्कजरजो मृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा। आपादकण्ठमरुशृङ्खल वेष्टिताङ्गा गाढं बृहन्निगडकोटि निकृष्टजङ्गा त्वन्नाम मन्त्रमनीष मनुजा स्मरन्त सदा स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराज दवानलाहि सङ्ग्रामवारिधि महोदर बन्धनोत्थं तस्याशु नाशमुपयाति भयं भियेव यस्तावकं सवमिमं मतिमानधीते स्रोतस्रजं तव जिनेन्द्र गुणे निबद्धां भक्त्या मया रुचिरवर्ण विचित्रपुष्पां धत्ते जनो यैह कण्ठगतामजस्रं तं मानतुङ्गमवशा। समुपैति लक्ष्मी। तं मानतुङ्गमवशा समुपैति लक्ष्मी। तं।